संस्कृत भाषा शिक्षण में आप सबका हार्दिक स्वागत है। पूर्व पाठों में हम चतुर्थी विभक्ति के बारे में जानकारी प्राप्त कर रहे थे। इस पाठ में भी चतुर्थी विभक्ति के बारे में और कुछ जानकारी प्राप्त करेंगे। नमो नमः। संस्कृत भाषा शिक्षणे भवतां सर्वेषां स्वागतम् अस्ति। पूर्वतन पाठे वयं चतुर्थी विभक्ति प्रयोगान् ज्ञातवन्तः कृतवन्तश्च। यथा इदानीं वयम् एतदपि ज्ञातवन्तः यत्र यस्मै दीयते तस्य चतुर्थी विभक्ति भवति इति। उदाहरणार्थम् इदानीं निर्वाहकः यात्रिकाय चीटिकां ददाति, पिता पुत्र्यै रसगोलकं ददाति, अध्यक्षः गायिकायै पुरस्कारं ददाति, अहं मित्राय कन्दुकं ददामि। इदानीं भवन्तः अपि एतादृशानि वाक्यानि वक्तुं शक्नुवन्ति। इदानीं वयं वदामः। इदानीं कः वदति? भवान् वदति। माता पुत्र्यै दुग्धं ददाति, अहं मित्राय पुस्तकं ददामि, अहं चरणाय लेखनीं ददामि, रामः कृष्णाय पुस्तकं ददाति, अहम् अभिषेकाय फलं ददामि, अहम् अंकिताय पुस्तकं ददामि। पुनः एकवारम्। अहम् अंकिताय पुस्तकं ददामि। भवति। शिक्षकः शिष्याय फलं ददाति, अहं नम्रताय उपनेत्रं ददाति, अहं नम्रतायै उपनेत्रं ददामि, अहं नम्रतायै उपनेत्रं ददामि। समीचीनम्। अहं दिव्यायै पुस्तकं ददामि, सीता आञ्जनेयाय चूडामणिं ददाति। एतावत् पर्यन्तं वयम् अकारान्त, आकारान्त, ईकारान्त इत्यादि शब्दानां चतुर्थी विभक्ति रूपाणि ज्ञातवन्तः। इतः परम् अन्यविध शब्दानां रूपाणि अपि वयं ज्ञास्यामः। यथा अहम् आरम्भे शब्दं लिखामि। कविः, कवये, अतिथिः, अतिथये, अध्यक्षः कवये पुरस्कारं ददाति, गृहस्थः अतिथये पानीयं ददाति, कविः कवये, अतिथिः अतिथये, कविः कवये, अतिथिः रविः रवये, कपिः मुनिः हरिः। एवमेव उकारान्त शब्दानामपि बन्धुः बन्धवे, अहं बन्धवे उपायनं ददामि, बन्धुः बन्धवे। शिशुः शिशवे, अहं शिशवे क्रीडनकं ददामि, शिशुः शिशवे। बन्धुः बन्धवे, शिशुः गुरुः गुरवे, साधुः साधवे। इदानीं वयम् अत्र अहं शब्दं दर्शयामि, एकैक शब्दं स्वीकृत्य वयं वाक्यानि वदामः। यदा अस्माकं गृहं प्रति अतिथिः आगच्छति तदा वयं
किं किं दद्मः? इदानीं वयं वदामः यथा अहम् अतिथये फलं ददामि, वदन्ति वा? अहम् अतिथये भोजनं ददामि। अहम् अतिथये वस्त्रं ददामि। अहम् अतिथये ताम्बूलं ददामि। ताम्बूलं स्वर्गे अपि न लभ्यते। अहम् अतिथये क्षीरं ददामि। अहम् अतिथये कषायं ददामि। मम मित्रम् अतिथये भोजनं ददामि। ददाति, पुनः एकवारं। मम मित्रम् अतिथये भोजनं ददाति। भवति। अहम् अतिथये धनं ददामि। उच्चैः वदतु। अहम् अतिथये धनं ददामि। अहम् अतिथये पुस्तकं ददामि। भवती अपि उच्चैः वदतु। अहम् अतिथये पुस्तकं ददामि। अहम् अतिथये रत्नं ददामि। उत्तमम्। अहम् अतिथये सुवर्णं ददामि। अहम् अतिथये दिनपत्रिकां ददामि। अहम् अतिथये लेखनीं ददामि। अहम् अतिथये वस्त्रं ददामि। अहम् अतिथये वज्रं ददामि। अहम् अतिथये मधुरं ददामि। इकारांत पुल्लिंग शब्दों के चतुर्थी विभक्ति रूप हरये, ऋषये ऐसे होते हैं और उकारांत पुल्लिंग शब्दों के विष्णवे, गुरवे ऐसे होते हैं। मंत्री अभिनेत्रे पदकं ददाति। भ्राता स्वस्रे शाटिकां ददाति। ऋकारांत शब्दानामपि एवं रूपाणि भवन्ति। अहं द्वित्रान् शब्दान् लिखामि। अभिनेता, अभिनेत्रे, दाता, दात्रे, स्वसा, स्वस्रे, हर्ता, पिता, भ्राता, माता, कर्ता, श्रोता, वक्ता, हंता, गंता। ऋकारांत पुल्लिंग शब्दों के चतुर्थी विभक्ति रूप पित्रे, भ्रात्रे ऐसे होते हैं। एतावत् पर्यन्तं वयम् एकवचन रूपाणि ज्ञातवन्तः। एवमेव एतेषां चतुर्थी विभक्ति बहुवचन रूपाणि अपि अत्यन्तं सुकराणि भवन्ति। यथा स्वामी सेवकेभ्यः वेतनं ददाति। स्वामी सेवकेभ्यः वेतनं ददाति। पुस्तकालयाध्यक्षः छात्रेभ्यः पुस्तकानि ददाति। पुस्तकालयाध्यक्षः छात्रेभ्यः पुस्तकानि ददाति इति। एवमेव आकारान्त स्त्रीलिंग शब्दानामपि यथा प्रमुखः गायिकाभ्यः पुरस्कारं ददाति। अहं भगिनीभ्यः पुष्पाणि ददामि। इदानीम् अहं तदपि लिखामि, बहुवचन रूपमपि लिखामि। गायिका एकवचनं गायिकायै, बहुवचनं गायिकाभ्यः।
भगिनी भगिन्यै कविः कवये कविः कविभ्यः तथैव अन्यानि रूपाणि अपि भवन्ति। अतिथिः बन्धुः शिशुः अभिनेता अत्र किञ्चित् भिन्न रूपं भवति। अभिनेता अभिनेत्रीभ्यः वदन्ति वा? अभिनेता दाता स्वसा स्वश्रीभ्यः। समीचीनम्। इदानीम् अहम् एतादृशान् शब्दान् वदामि, भवन्तः बहुवचन रूपाणि वदन्ति। हाँ, यथा देवः देवेभ्यः, चालकः छात्रः भक्तः वैद्यः शिक्षकः पुरुषः वैद्याभ्यः वदन्तु। गायिका नायिका उच्चैः। महिला बालिका आचार्य भक्ता भगिनी भगिनीभ्यः भगिनी जननी देवी सखी तरुणी कवयित्री कर्मकरी मुनिः मुनिभ्यः सेनापतिः कपिः ऋषिः अतिथिः पतिः कविः गुरुः बन्धुः पटुः शिशुः प्रभुः साधुः धेनुः व्यक्तिः युवतिः श्रुतिः मतिः स्मृतिः भ्राता भ्रातृभ्यः किञ्चित् भिन्नं भवति। हाँ? भ्राता दाता प्रष्टा वक्ता दाता नेता द्रष्टा वयं सर्वविध शब्दानाम् अपि एकवचन रूपाणि बहुवचन रूपाणि च ज्ञातवन्तः। इदानीं कोष्टक सहाय्येन वयम् एकम् अभ्यासं कुर्मः। अत्र कतिचन शब्दाः सन्ति, तेषां सहाय्येन वयं वाक्यानि रचयामः। आरम्भे अहम् एकं वाक्यं रचयित्वा दर्शयामि। एकं वाक्यं वाक्यद्वयं वा रचयामि, अनन्तरं भवन्तः सर्वे रचयिष्यन्ति। यथा नृपः कविः ददाति, नृपः कवये ददाति। नृपः कस्मै ददाति? नृपः कवयः ददाति। नृपः कविभ्यः ददाति। नृपः केभ्यः ददाति? एतेन प्रकारेण अस्माभिः वाक्यानि रचनीयानि। इदानीम् अहं दण्डेन सूचयामि, भवन्तः वाक्यानि रचयन्ति। नृपः कविः राङ्कवाणि ददाति। नृपः कविः राङ्कवाणि ददाति। कवयः वदन्तु।
नृपः कपिः खाद्यं ददाति। कपयः जननी पटुः यंत्राणि ददाति। पटवः जंतुः अग्रे अहो, अद्य कक्ष्यायां बहूनि चित्राणि सन्ति। आम्, सर्वे आगतवन्तः वा? किन्तु महेशः न आगच्छति। भवतु, अहं सर्वेभ्यः एकैकं चित्रं ददामि। वृक्षस्य चित्रम् अस्ति, वृक्षस्य चित्रं श्रीप्रदायै ददामि। भवनस्य चित्रम् अस्ति, भवनस्य चित्रं दीपिकायै ददामि। मान्ये, मह्यं भवनस्य चित्रं ददातु। अस्तु, भवत्यै अपि भवनस्य चित्रमेव ददामि। तस्मै पुष्पस्य चित्रं ददातु। अस्तु, गणेशाय पुष्पस्य चित्रं ददामि। निकितायै चित्रं न ददामि, सा कोलाहलं करोति। अहं कोलाहलं न करोमि। अस्तु, भवत्यै अपि चित्रं ददामि। महेशाय समुद्रस्य चित्रं ददामि। प्रीत्यै मार्गस्य चित्रं ददामि। कृष्णस्य चित्रम् अस्ति किल, कृष्णस्य चित्रं लतायै ददामि। ओ, पर्वतस्य चित्रमपि अस्ति, पर्वतस्य चित्रं मालायै ददामि। सर्वे इदानीं स्वस्वचित्रं दृष्ट्वा पञ्च वाक्यानि संस्कृते लिखन्तु। अस्तु, अस्तु। वयम् एकं सुभाषितं शृणुमः। यथा हेकेन चक्रेण न रथस्य गतिर्भवेत्, यथा हेकेन चक्रेण न रथस्य गतिर्भवेत्, एवं पुरुषकारेण विना दैवं न सिद्ध्यति। यथा हेकेन चक्रेण न रथस्य गतिर्भवेत्, एवं पुरुषकारेण विना दैवं न सिद्ध्यति। एवं पुरुषकारेण विना दैवं न सिद्ध्यति। सुभाषितस्य अर्थः एवम् अस्ति
यथा रथस्य केवलम् एकेन एव चक्रेण गतिः न भवति, तदर्थं चक्रद्वयमपि अपेक्षितं। तथैव भाग्येन सह पुरुषार्थस्य अपि आवश्यकता भवति। जीवन रथस्य पुरुषार्थः भाग्यं च एतत् चक्रद्वयम् इव भवति। अतः अस्माभिः सर्वमपि भाग्याधीनम् एव इति मत्वा मौनं न आश्रयणीयम्। वयं प्रयत्नं कुर्मः, परिश्रमं च कुर्मः, तेनैव अस्माकं कार्यं सेत्स्यति, फलं च प्राप्स्यामः। सुभाषित का अर्थ, जैसे रथ के एक चक्के के ना होने से रथ नहीं चल सकता, वैसे ही दैव के साथ पुरुषार्थ की भी आवश्यकता होती है। पुरुषार्थ और दैव ये दोनों जीवन रथ के दो चक्र हैं। अहम् इदानीम् एकां कथां वदामि, भवन्तः सावधानेन मनसा शृण्वन्तु। पुरातनकाले कश्चन महाराजः आसीत्। सः राज्यशासने अनासक्तः जातः। अतः गच्छता कालेन तस्य राज्यस्य दुस्थितिः आगता। तस्य राज्ये यद्यपि अनेके मन्त्रिणः आसन्, किन्तु ते सर्वे अपि मन्त्रिणः राजा इव भोगलोलुपाः एव आसन्। तत्र सज्जनाः अपि केचन मन्त्रिणः आसन्, किन्तु ते सर्वे चिन्तयन्ति स्म, यदि वयं राजानं किमपि वदेम तर्हि राजा कुपितः भवेत् इति चिन्तयन्तः ते किमपि न वदन्ति स्म। तेषु एव मन्त्रिषु अन्यतमः निश्चयं कृतवान् यत् अहम् एतं राजानं बोधयामि एव इति। एकस्मिन् दिने राजा उद्यानं वायुविहारार्थं गतवान्। तस्य प्रत्यागमन समये सायंकालः अभवत्। पक्षिणां कलरवः श्रूयते स्म। तदा मन्त्री पक्षिणां कलरवं श्रुत्वा सः द्वौपि कर्णौ श्रद्धया दत्त्वा पक्षिणः वार्तालापं श्रोतुम् आरब्धवान्। एतत् दृष्ट्वा राजा आश्चर्यचकितः। सः मन्त्रिणं पृच्छति, किं भोः, भवान् किं शृणोति? तदा मन्त्री सः वक्तुं न इष्टवान् इव। तदा महाराजः पुनः पुनः अनुरोधं कृतवान्। अन्ते च मन्त्री उक्तवान्, अहं पक्षिणां भाषां जानामि। ते द्वे अपि पक्षिण्यौ। एका पक्षिणी स्वपुत्रीम् अन्यस्याः पुत्राय दातुम् इच्छति। तदा अपरा पक्षिणी वदति, तदर्थम् अहं वरदक्षिणाम् इच्छामि। किं वरदक्षिणाम् इच्छति इति पृच्छति। तदा पक्षिणी वदति, मह्यं 50 विनष्टाः ग्रामाः दातव्याः इति। तदा अपरा पक्षिणी उक्तवती, 50 ग्रामाः किमर्थम्? अहं तु 100 ग्रामान् अपि दातुं शक्नोमि। तदा अन्या पुनः पृच्छति, कथं भवती एवं वदति? तदा सा पक्षिणी उक्तवती, यावत्पर्यन्तम् एषः महाराजः अत्र शासनं करोति तावत्पर्यन्तं तु विनश्यतां ग्रामाणां संख्या वर्धमाना एव भविष्यति। अतः अहं भवत्यै ग्रामान् दातुं शक्नोमि इति। एतत् श्रुत्वा महाराजः मौनी अभवत्। तद्दृष्ट्वा मन्त्री उक्तवान्, एतादृशम् अपभाषणं कुर्वत्यो ते पक्षिण्यौ अहं मारयामि किम् इति। महाराजः उक्तवान्, मास्तु मास्तु, अहं भवतः आशयं ज्ञातवान्। इतः परम् अहं भवन्तं
प्रधानमन्त्रिणं करिष्यामि। अपि च एतस्याः पक्षिण्याः एतत् वाक्यं यथा असत्यं भवेत् तथा भवान् सर्वाणि कार्याणि विदधातु। अहम् अपि भवतः साहाय्यं करिष्यामि। मया किं किं करणीयम् इत्यपि भवान् सूचयतु। महाराजस्य ज्ञानोदयः अभवत् इति ज्ञात्वा मन्त्री नितरां सन्तुष्टः। कथायाः अर्थं ज्ञातवन्तः खलु? धन्यवादः। नमो नमः। इसी के साथ अब यह पाठ समाप्त होता है। अगले पाठ में हम फिर मिलेंगे। तब तक के लिए धन्यवाद।